नो अष्टाकपालः श्री वेंकट निवासाय श्रीनिवासाय ते नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्व विघ्नोपशान्तये। श्री गोविंद गोविंद गोविंद। अथ भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे आदिवराह क्षेत्रे वेंकटाचले कल्याणमंडपे भगवत भागवत आचार्याणां सन्निधौ एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य परव्यूह विभव अंतर्यामी अर्चावतार रूपस्य श्री भू नीला समेत श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवम् अस्य यजमानस्य अंदरू मी गोत्राన్ని మనసులో స్మరించండి। మీ పేరుని మీ ధర్మపత్ని పేరుని మీ పిల్లల పేర్లని మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి। అందరూ చెప్పండి। మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య क्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थम सत्संतान सौभाग्य सिद्ध्यर्थम राजद्वारे राजमुखे सर्व अनुकूल सिद्ध्यर्थम श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवम् श्री वैखानस भगवच्छास्त्र मार्गेण आचार्य मुखेन अहं कारयिष्ये सर्वं श्री श्रीनिवास अर्पणमस्तु।
विश्वक्सेनं चतुर्बाहुं सिंहचक्रसमन्वितं जयापतिं शृङ्गकेतं सुपुष्परथवाहनं पूर्वाषाढोद्भवं देवं दक्षिणामुखमर्चयेत् आग्नेयो यस्मात् चिरामहे त्वा विश्वे सदा त्वं महितो न शम्भो मयिराजन्देर्होदन्निधत्तां प्रयिष्यामदेशो विबधानामनादर्यामे सस्तान्दनिदान् दधात पद्मागारमण्डले बुम्बुः विश्वक्सेनमावाहयामि ओं भुवः शान्तमावाहयामि भोगं सुवः हरमावाहयामि ओं भूर्भुवस्वः अमितमावाहयामि नित्यानुपायनमावाहयामि तद्दक्षिणे सूत्रमतीमावाहयामि वामे जगामावाहयामि सूत्रमती जगा समेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्मात् नान्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां परिसमाप्य च कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भिरनुज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वाच्यताम् सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु प्रजापति प्रजतां प्रजापतिः शां जन्तु घोराणि शां जन्तु पापानि शां जन्तु गीतयः शुभानि वर्धन्तां शुभानि शां जन्तु घोराणि शां जन्तु पापानि शां जन्तु गीतयः शुभानि वर्धन्तां शुभानि शां जन्तु घोराणि शां जन्तु पापानि शां जन्तु गीतयः शुभानि वर्धन्तां शुभानि ओम अतो देवा अवन्तु न यतो विष्णुर्विचक्रमे पृथिव्या सप्तधा भविः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य वागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य गित्यस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिमे पचक्षुरा ददं तद्विप्रासो विपन्यभोजा गृवागुं सस्समिन्धते विष्णोर्यत्परमं पदं द्रविणोदाद्रविणसस्तुरस्य द्रविणोदास्सनरस्य प्रियं सते द्रविणोदा वीरमदे मिषन्नो द्रविणोधारा आसते दीर्घमायुः यत्पुण्यं नक्षत्रं तद्भक्कुर्मीतोपव्युषं यदा मयि सूर्यमुदेति अथ नक्षत्रं नयति यावति तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कर्मेत यत्कारी स्यात् पुण्याः एव करते ओं भूः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोत्तमकर्माङ्गं सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इंद्रो वृद्धश्रमा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु पूर्वोक्त कर्मणि पूर्वोक्त यजमानाय पुण्याहं स्वस्तिं भवन्तो भ्रुवन्तु कर्मणि स्वस्ति वृद्ध्यास्म हव्यैर्नमसोपसत्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान हविषा वर्धयन्तः सितञ्जीवेम सरतः समीराः ओं भूः पूर्वोक्त कर्मणि पूर्वोक्त यजमानाय पुण्याहं ऋद्धिं भवन्तो भ्रवन्ते कर्म ऋध्यतां ऋद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानपूर्जे तथातन महेरणाय चक्षसे यो वश्यवदमोरसस्तस्य भार्यते हरः उशतीर्म मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा जनः हिरण्यवर्णाशुदयः पावकायाशुदादत्तस्य भोजास्विन्द्रः पवमानस्सुवर्जनः पवित्रेण विदर्शनिः यः पोता सपुनातुमा पुनन्तु मा देवजनाः पुनन्तु मनबोधिया पुनन्तु विश्व आजवः जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवनीत्यते अग्ने कृत्वा कृतो कुम्रणु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्ये भक्मे स्तनवो वीतपृष्ठाः त्वया मदन्तः सदमार्त्येषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातप्राणेनेषु नो मयो भूः द्यावा पृथिवी पयसा पयोभिः अर्तावरे यज्ञये मा पुनीतां बृहद्भिः सवितस्त्रुभिः वरिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यं कुशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरुध्येति ऋषभिः संहृतकं रसं सर्वकं सपूतमश्नाति सुदितं मातरिष्वना पावमानीर्यो अध्येति ऋषिभिः संहृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधूतकं पावमानी स्वस्त्यजनीः सुदुःखा हि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणी स्मृतकं हितं पावमानीर्तिशन्तु नः इमं लोकमथो अमं कामान् समर्थयन्तु नः
देवैर्देवैः समाभृताः पापवाणी स्वस्त्यजनीः सुदुःखाः घृतश्चितः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हिनं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु मा राजापत्यं पवित्रम् शतोद्यामकं हिरण्मयम् तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्वनेते सह मा पुनातु सोमस्वस्त्यावरुणः समीच्या यमो राजा प्रमृणाभिपुनातु मा जातमेधा मूर्जयन्त्या पुनातु तच्छंयोरावृणीमहे गातिं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातुभेषणम् शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्रात्यां दिशि देवार्पितो मार्जयन्तां दक्षिणायां दिशि माशाः पितरो मार्जयन्तां प्रतीत्यां दिशि वृथा पशवो मार्जयन्तामुदीत्यां दिश्यापवोषधयो वनस्पतयो मार्जयन्तामूर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपधर्मार्जयन्तामतोधराधरेर्नायेभ्यो मार्जयन्ताम् अणोरणीयान् महतो महीयान् आत्मा गुहायां निहितोऽस्य जन्तोः तमकृनुमस्य दिवेतशोको धातु प्रसादान् महिमानमीशम् सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोकायेषु चरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्ता अतः समुद्रा गिरयश्च सर्वेऽस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतस्य विश्वावोषधयो रसाश्च येनेश भूतस्तिष्ठत्यन्तरात्मा ब्रह्मादेवानां पदवीष्टमीनां ऋषर्विप्राणां महिषो मृगाणां श्येन गृध्रानागस्वधिधर्मणानागुं सोमः पवित्रमत्ये तीरे भन्ने वरुणाय नमः विश्वक्सेनाय नमः पुनः पादर्घ्याचमनीयं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः यथा सुखं यथा स्थानं प्रवेशयामि शोभनार्थम् क्षेमाय पुनरागमनाय च
वैवाहिकोत्सवकर्माङ्गम् प्रतिसरबन्धनदेवताराधनं करिष्ये ओं यमर्पयन्ति मनयो हविर्योजो हि दानर्विबुधा विराजन्ने तम्मयदोषा यस्याननाग्नं विपिना निपतन्तु ओं शेषमावाहयामि सहस्रशीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि रक्षासूत्रदेवताय नमः शेषाय नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुष्पाणि समर्पयामि कुटोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ओं स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यनीतरनर्वणाः स्वस्ति पूषा असुरो दधातन स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुभवप्रवामहे सोमं स्वस्ति भुवानस्य यस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसोरग्निस्वस्तये देवा मन्त्रभवस्वस्तये स्वस्ति नो रुद्रः पात्तं हासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति बन्धा मनोजनेम सूर्या चन्द्रमसा विवा पुनर्दशताज्ञाता जानता संगामेमहि स्वस्ति जानन्तार्क्षमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरग्नमिन्द्रासकं समत्सु बृहत्यशो नावामिवारोहेम अम्भोमुचामाङ्गिरसङ्गयं च स्वस्त्यात्रेयं मनासा चतार्क्ष्यम् प्रजातमानिशरणं प्रपद्ये स्वस्ति सम्बाधेष्वभायन्नो अस्तु शुभागुं शुभाम्
विनायकस्य श्री भूनिना समेत श्रीनिवास स्वामिनः वैवाहिकोत्सवकर्माङ्गमोपासनाग्नो आघारं कर्म करिष्ये ओम ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा वृत्वामशं शुद्ध आसीर्वान् ममक्ते इन्द्रशुद्धो न आगहि शुद्धशुद्धाभिरोतमिः शुद्धोर्यं निधार्य शुद्धो ममद्दिशों यः इन्द्रशुद्धो हिनोर्यं शुद्धो रत्राणि दाशने शुद्धो वृत्राणि जिग्नसे शुद्धो वाजं शिरासति मयि देवाद्रविणमाजिदन्तां मय्यासेन स्वमय देवहोतिः मानिकांगतमच्चनाहं विश्वे देवासो अधिपूजयामि देवी षडर्वेर्नकृणोत विश्वे देवास यहवीर्यत्थं महास्महि प्रतिजामातनोभिर्मारधामत्वशते सोमराजन् अग्निर्मन्युं प्रतिनिधन् पुरस्तादब्धो गोपा परिबाहिनस्तं प्रत्यञ्चो यन्तनुगतः पुनस्ते महिषाञ्चित्तं प्रबुधा विनेशते जातवेदो भुवनस्य रेतयः सिञ्चतपसो यद्यनिष्यते अग्निमश्वत्तादिनिह व्यवाहकं शमे गर्भाञ्जनगिन्योमयो भूः घृतप्रदीको घृतयो निरग्निघृतैः समिद्धो घृतमस्यान्नम् घृतप्रशस्त्वादरितो वहन्ति घृतं पिबन् शिखिताजिक्षिदेवान् आयुर्ता अग्नेः विनोदिषाणो घृतप्रदीको घृतयो निरेधे घृतं पीत्वा मधुजारगव्यं विदेव पुत्रमभिरक्षतादिमम् अतितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसमितप्रसुवा ब्रह्मजिज्ञानं प्रथमं पुरस्तादुषीमतः वेन आवह स बुद्ध्या पुपमा अस्य विष्टा सदस्य यो नमसदस्य विमः ओं भू ब्रह्माणमावाहयामि ओं भुव प्रजापतिमावाहयामि ओं स्वपितामहमावाहयामि ओं भूर्भवस्वरि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः आसनं समर्पयामि सोमो धेनुकं सोमो अर्वन्तमाशुकं सोमो वीरङ्करमन्यन्द्रादो सारण्यभित्यकं सुभेगं तस्त्रवणं योतनाच तस्मै ओं भू सोममावाहयामि ओं भवर्यज्ञाङ्कमावाहयामि ओं सवरिन्दमावाहयामि ओं भूर्भवस्वश्चन्द्रमावाहयामि सोमस्य ईदामासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्वन्नागस्य पुष्णेयमानोऽस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तुत्रेमं यज्ञं यजमानं च धेः ओं प्रोक्ष्या सोमप्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्वन्नागस्य पुष्णेयमानोऽस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तुत्रेमं यज्ञं यजमानं च धेः ओं प्रोक्ष्या पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वायुभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावने स्तः परुषरस पवित्रे स्तो वैष्णव्यो देवसविदप्रथमपुनात् तच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिरापो देवीरग्रे पवो अग्रे गोमोऽग्रियमं यज्ञं नयनाग्रे यज्ञपतिं धत्त युष्मानिन्द्रो वृणीत वृत्रतूर्ये योजमिन्द्रमवृणीर्थं वृत्रतूर्ये प्रोक्षितास्था ॐ विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि यामिनारायणमावाहयामि ब्रह्मण्णपप्रणेष्यामि यजमानवाचं यज्ञाप्रणय यज्ञं देवतावर्धयत्वन्नागस्य पत्नेजमानोऽस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तुत्रेमं यज्ञं यजमानं च धेः ओं प्रणया सोमापप्रणेष्यामि यजमानवाचं यज्ञाप्रणय यज्ञं देवतावर्धयत्वन्नागस्य पुष्णेजमानोऽस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तुत्रेमं यज्ञं यजमानं च धेः ओं प्रणया कोपप्रणयित समप्रणयित्वापो नेमि प्रणयानि यज्ञकं सकं साधयन्तनः इदं वदन्ते कृतपृष्टापदागसहस्रपोषं यजमानेञ्चतीः कोवो जनक्त सवो जनक्त संविशन्तान्ते वीरविषपात्राणि देव यत्यायै प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसुनावाहयामि मरुतावाहयामि रुद्राणावाहयामि अपवपस्पृश्य श्रीमहाविष्णुमावाहयामि बृहत्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि सुनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि महिमाहि यज्ञमावाहयामि यज्ञविश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतये कृष्णरूपामि ब्रह्मणे कृष्णरूपामि इन्द्राय कृष्णरूपामि अग्नये कृष्णरूपामि सोमाय कृष्णरूपामि अग्नये कृष्णरूपामि सोमाय कृष्णरूपामि अग्निशोमाभ्यां कृष्णरूपामि प्रजापतये कृष्णरूपामि ब्रह्मणे कृष्णरूपामि इन्द्राय कृष्णरूपामि वसुभ्यो कृष्णरूपामि मरुद्भ्यो कृष्णरूपामि रुद्रेभ्यो कृष्णरूपामि अपवपस्पृश्य श्रीमहाविष्णवे कृष्णरूपामि बृहत्पतये कृष्णरूपामि मित्राय कृष्णरूपामि वरुणाय कृष्णरूपामि आदित्येभ्यो कृष्णरूपामि अष्टभ्यां कृष्णरूपामि पुष्णे कृष्णरूपामि कक्षाय कृष्णरूपामि कक्षदेवतसोमाय कृष्णरूपामि महिमाहि यज्ञाय कृष्णरूपामि यज्ञविश्वेभ्यो देवेभ्यो कृष्णरूपामि सर्वदेवेभ्यो कृष्णरूपामि नाज्यं तर्पितस्त्रयामि जलं तर्पितस्त्रयामि अग्नेत्योदरसि समितिसि स्वाहा अमृतमजमारुणमसि अन्तरितमृक्षोऽन्तरिता अरातयः प्रतिष्ठमृक्षप्रतिष्ठा अरातयः चित्पतिस्थापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्थापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा देवस्तापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा करसम्पूर्णावासमिथो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वा अभ्यर्च्य अक्षत आच्यतुर्भिर्मामे क्मेष्टकाधेन वस्सन्त्वेका च
శతంజ సహస్రం జాయుధం జనగిరం ప్రగిరం చార్పదం జన్యర్పదం సమత్రస్య మధ్యంజాంతస్య పరార్థస్య మామే అగ్నైష్టకాధేనవః సంతు ఇంద్రాయ నమః అగ్నయే నమః యమాయ నమః నిరుదయే నమః వరుణాయ నమః వాయమే నమః కుబేరాయ నమః ఈశానాయ నమః అగ్నయే నమః జాతవేదసే నమః సుహూజసే నమః జనాప్రభవే నమః విసర్పిణే నమః వైశ్వానరాయ నమః జాతవేదసే నమః అదితేన మన్యస్వ అనమదేన మన్యస్వ సరస్వదేన మన్యస్వ దేవసవిత ప్రసుమా షష్టిశతసహస్రాణ్యమర్పుదమానయా అయంత యత్న ఆత్మా జాతవేదస్తే నేత్యస్వ వర్తస్వచేద్వర్తయదాస్మాన్ పృథిగా పశుభిర్బ్రహ్మవర్తసేనాన్నాద్యేన సమేధయస్వాహా సమేధయస్వాహా వాయువ్యాదాగ్నేయాంతం ప్రజాపతయే స్వాహా నైరుత్యాదీశానాంతం ఇంద్రాయ స్వాహా అగ్నయే స్వాహా సోమాయ స్వాహా అగ్నిసోమాభ్యాగు స్వాహా ప్రజాపతయే స్వాహా బ్రహ్మణే స్వాహా ఇంద్రాయ స్వాహా వసుభ్య స్వాహా మరుద్భ్య స్వాహా రుద్రేభ్య స్వాహా ఆపామోపస్పృశ్య శ్రీ మహావిష్ణవే స్వాహా బృహస్పతయే స్వాహా మిత్రాయ స్వాహా వరుణాయ స్వాహా ఆదిత్యేభ్య స్వాహా అశ్విభ్యాగు స్వాహా పూష్ణే స్వాహా కక్షాయ స్వాహా కక్షదేవత సోమాయ స్వాహా మహిమాహి యజ్ఞాయ స్వాహా యజ్ఞదేవత విశ్వేభ్యో దేవేభ్య స్వాహా సర్వదేవేభ్య స్వాహా ద్రవ్యాభికార్యాచరం సామిత్ర్యా గృహీత్వా చక్మా వ్యాహృతేర్జుహోతి ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం శుభ స్వాహా ఓం భూర్భువస్సుభ స్వాహా అదితేన్వమగ్గుస్తాః అనుమదేన్వమగ్గుస్తాః సరస్వదేన్వమగ్గుస్తాః దేవసమిత ప్రాసామీః అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలా సమేత శ్రీనివాస స్వామినః వైవాహికోత్తమకర్మాంగం ఔపాసనాగ్నమాఘారాంతే స్వరమంత్రాక్షరక్రియాదోష ప్రాగచిత్తార్థమతో నేమాది వైష్ణవహోమం కరిష్యే అదితేన మన్యస్వ అనుమదేన మన్యస్వ సరస్వదేన మన్యస్వ దేవసమిత ప్రసమా ఓం అతో దేవా అవంతనాయతో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభిः స్వాహా ఇదం విష్ణుర్విచక్రమే త్రేధానతధేమదం సమో నమస్యవాగం సురే స్వాహా త్రీణి విచక్రమే విష్ణుర్గోపాదాభ్యः తతో ధర్మాణి ధారయన్ స్వాహా విష్ణోః కర్మాణి పశ్యతి యతో వ్రతాని పుష్పశే ఇంద్రస్య గిత్యస్సఖా స్వాహా తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూర్యः దిమే చక్షుణా తదగ్గ స్వాహా తత్పిప్రాసోపి పుణ్యమోజాగ్రవాగం సస్సమింధతే విష్ణోర్యత్పరమం పదగ్గ స్వాహా ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం శుభ స్వాహా ఓం భూర్భువస్సుభ స్వాహా అదితేన్వమగ్గుస్తాః అనుమదేన్వమగ్గుస్తాః సరస్వదేన్వమగ్గుస్తాః దేవసమిత ప్రాసామీః కంటిమయ్యని చేతలు కన్నుల పండుగగాను పెంటలైన ముచ్చటలే ప్రియము నీకు కంటిమయ్యని చేతలు కన్నుల పండుగగాను పెంటలైన ముచ్చటలే ప్రియము నీకు కంటిమయ్యని చేతలు కన్నుల పండుగగాను మంతన మాడేటి వేళ మజ్జన మాడేటి వేళ ఇంటి తోడి సరసములు ఇంపులు నీకు మంతన మాడేటి వేళ మజ్జన మాడేటి వేళ ఇంటి తోడి సరసములు ఇంపులు నీకు అంతలో కప్పురగాపు అవధరించేటి వేళ సంతతపు వసంతము సవులు నీకు అంతలో కప్పురగాపు అవధరించేటి వేళ సంతతపు వసంతము సవులు నీకు కంటిమయ్యని చేతలు కన్నుల పండుగగాను
పెంటలైన ముచ్చటలే ప్రియము నీకు కంటిమయ్యని చేతలు కన్నుల పండుగగాను పొందుల వేళల తట్టు పుడుగు పూసేటి వేళ ఇందుముఖి తోడి మాటలు ఇతవు నీకు పొందుల వేళల తట్టు పుడుగు పూసేటి వేళ ఇందుముఖి తోడి మాటలు ఇతవు నీకు చెన్నమ్మి పూనడలు సింగారించుకునే వేళ నాదుల మోవీవులు వేడుక నీకు చెన్నమ్మి పూనడలు సింగారించుకునే వేళ నాదుల మోవీవులు వేడుక నీకు దశాస్యాం పుత్రానాధేహి పతిమేకాదశం కృధి ఓం ఓం శ్రౌతస్మార్తాదికం కర్మణి కిలం येन सूत्रितं तस्मै समस्तवेदार्थविदे विघनसे नमः नारायणं सकमनं सकलामरेन्द्रं वैखानसं मम गुरुं निगमागमेन्द्रं भृग्वत्रिकस्य पमरीचिमखान्मुनीन्द्रान् सर्वानहं कुलगुरून् प्रणमामि मूर्धना अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममाणानाम् अनेककोटिब्रह्माण्डानाम् एकतमे पृथिव्युक्तेजो वायुव्याकाश अहङ्कारमहदौ व्यक्ताख्य सप्तावरणीरावृते अस्मिन् महदि ब्रह्माण्डे आधारशक्ति श्रीवराहकूर्मानन्ताष्टदिक्कजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानाम् ऊर्ध्वभागे भूलोके भवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अधोभागे महानालायमानस्य मणिराजस्य शेषस्य सहस्रभनामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामनकुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दण्डि शुण्डादण्डोत्तम्भिते अमरावते तेजोपते संयमने रक्षोपते सिन्धुपते गन्धवत्यलकापते यशोपतेत्यष्टदेवपते विराजिते इंद्राग्नियमनिर्विधिवर्णवायुकुबेर ईशानाख्य अष्टलोकबालक परिपालिते लोकालोकाचलपलयिते लवणेक्षुसुरा सर्पितधिक्षीर शुद्धोदगाख्य सप्तार्णव परिवृते जम्भूप्लक्ष कुशक्रौञ्च शाकशाल्मलि पुष्पराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलय सख्य अदृक्षद्विन्ध्यपारियात्राख्य सप्तकुलपर्वत विराजिते भारत किं पुरुषहारीलावृत भद्राश्वकेतु कमालक हिरण्यकनमनक कुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे मम अनेक जन्मसु यह जन्मनि च एतत् क्षणपर्यन्तं बाल्ययौवनकौमारवार्तिकेश्वरहजिप्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं दश पूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामातपसङ्घातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्या चले सूर्यमण्डलपर्यन्तं कृतरासेन एकैकतिनापकर्षणक्रमेण सर्वरास्यपकर्षणसंहितकाले श्रीहरिलोके निवाससित्यर्थं त्रिगणीकृताग्निष्टोम अदिरात्राप्तोर्यामसान्तपणपाजपेञ्जपुण्डरीकाश्वमेधाधि शतक्रतुपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्य पदमिति चतुर्विध मोक्षफलसित्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चावतार स्वरूपस्य श्री भूनिलासमेत श्री श्रीनिवास स्वामिनः
श्री विखणो मणीन्द्रमदानुसारिभिर्भृक्वादिभिर्मन्वादिभिर्वसिष्ठादिभिः दिव्य महर्षिभिः ऋक्त गुह्य धर्म पुराण इतिहास कल्पोक्त सकल फलावाप्यर्थं कन्यादानं करिष्ये। ओम अस्य श्रीमदादिनारायणस्य अनेक कोटि ब्रह्मांड नायकस्य अनंत कल्याण गुणगणगाम्भीर्यस्य दिव्यमंगल विग्रहस्य सिंहचक्रशार्ंग कौमोदके नंदकस्य श्रीमतो वैकुंठनायकस्य श्रीमद्वैखानस भगवत शास्त्र प्रकारेण आंगीरसभारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह विभव अंतर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणो नत्रे आंगीरसभारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारण भूषस्य मूल प्रकृते स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रय कर्मणो ख्याति वशात् व्युत्पत्ति स्थितिलय कारण भूषस्य श्री महाविष्णोः परवासुदेव शर्मणः पौत्राय आंगीरसभारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुट मुकुट मणिगण विजृंभित पादारविंदस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय आंगीरसभारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय दिव्य पीतांबरधराय दिव्यमाल्योभिः शोभिताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्य यौवन स्वभाव लावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवासवर ब्रह्मणे वराय ऋग्यजुस्सामाधर्मण सकल वेदाध्यायिनी भार्गवस्यमन आप्नुमान और्वमैदल पंचारुषेय प्रवरान्विता भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना सम्मोहन संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अयोनिजां भृगोः संकल्पतनयां उत्तर फल्गुणी नक्षत्रे कन्यारासौ जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां दास्यामि। ऋग्यजुस्सामाधर्मण सकल वेदाध्यायिनीं काश्यप आवत्सारणे ध्रुवत्रयारुषेय प्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालंकारपतीं सर्वांगना सम्मोहन संसेवित पादारविन्दां श्री महाविष्णोः अत्यंत मनोहरीं अत्यंत सौंदर्यवतीं बहु श्यामलांगीं कश्यप प्रजापतेः संकल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री भूदेवी नाम्नीं इमां कन्यां दास्यामि। कन्यां कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजगीर्षया कन्यां सालंकृतां साध्वीं सुशीलाय सुमेधसे प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु।
राजानमसृजता तन्त्रयो वेदा अन्वसृज्यन्ता तान् हस्ते कुरुता अथः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणमुहूर्तः सुमुहूर्तो अस्तु ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रस्याग्निश्च राष्ट्रं धारयतां ध्रुवम् ध्रुवं ध्रुवेण हविषाभिसोमं वृषामसि अथात इन्द्रः केवलीर्विषां बलिहृदस्करते प्रजापतिः सोमकुं राजानमसृजता तन्त्रयो वेदा अन्वसृज्यन्ता तान् हस्ते कुरुता अथः सीता सावित्री भूदेव्यै नमः माङ्गल्यधारणमुहूर्तः सुमुहूर्तो अस्तु శోభన పాడేము
स्वाहा पुन्नो अग्निवृणस्य विद्वान् देवस्य हेडो मया सतीष्ठाः यजिष्ठो बह्नितमस्सोषिडानो विश्वान् द्वेषागं सिप्रममध्यस्मत् स्वाहा सत्तन्नो अग्ने मम भवते नेदिष्टो अस्यावशतो व्यष्टौ अपयक्ष्मणावरणकं रणानो वेहमृडेकं सहवो नयेधि स्वाहा त्वमग्ने अयास्यया सन्मनसाहितः अयासनः व्यमोहिने जानो देहिभिः षड्ग स्वाहा ॐ भू स्वाहा आवं भव स्वाहा आवं सव स्वाहा आवं भूर्भव स्व स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवेतः प्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गमुपासनाग्नौ लाजहोमं करिष्ये अदितेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवेतः प्रसुमा इमान् लाजानामित्यभिकार्या ॐ इमान् लाजानापपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयन्नार्युपभ्रूतेऽग्नौ लाजानापपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा बुधायुषा स्वायुषो दोषधेनागुं रसेनोत्पद्यन्यस्य सुष्मेनोधस्ताममृतागुम् अनु विश्वाबुधत्वया वयं धाराबुधन्या इमा अतिगाहे महिद्विषः इमान् लाजानापपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयन्नार्युपभ्रूतेऽग्नौ लाजानापपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानापपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयन्नार्युपभ्रूतेऽग्नौ लाजानापपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा ॐ सव स्वाहा ॐ भूर्भव स्व स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गमुपासनाग्नौ सर्वप्रायश्चित्तार्थमतो देवादिवैष्णवहोमं करिष्ये अदितेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितः प्रसुमा ॐ मतो देवा अवन्दनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधानतरे पदं समूढमस्य भागं सुरे स्वाहा त्रीणि पदां विचक्रमे विष्णुर्गोमा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यति यतो प्रदानि पुष्पसे इन्द्रस्य गित्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिमे पदक्षुणादर्ग स्वाहा तद्विप्रासोऽपि पञ्चमोजाक्रमागं सस्समिन्धते विष्णोर्यत्परमं पदग स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा ॐ सव स्वाहा ॐ भूर्भव स्व स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गमुपासनाग्नौ कर्मसात्पुण्यार्थम् उपृष्टादन्त होमं करिष्ये अदितेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितः प्रथमा यदस्य कर्मणोत्यदेर्घं यद्वान्योनमिहाकरम् अग्निश्चस्विष्टकृद्विद्वान् सर्वगुस्विष्टकं दुहदङ्गनोतु स्वाहा अग्नये स्विष्टकृते दुहदहुताहुतीनां कामानागं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नमतये स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा येधोऽस्येति धीमहि स्वाहा समेधसि तेजोषि तेजोमयेधेहि स्वाहा यमस्य धीमहि मृत्योर्मे माहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे माहि स्वाहा
सोमस्य धीमहि चित्तं मे बाहि स्वाहा वायोर्धीमहि प्राणान् मे बाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे बाहि स्वाहा सप्तदे अग्ने समित सप्तदिक्मा सप्तऋषिः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्मा यन्ति सप्तयो नीरापरस्वा कृतेन स्वाहा प्रतधान विद्वान् रष्टुभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं द्यौर्भुक्तं प्रथमे भुक्तं वोषधिमनस्पतिगन्धर्वापत्रसस्यैव भुक्तम् अग्निर्जीर्णं वेदिर्जीर्णं द्यौर्जीर्णं पृथिवी जीर्णं वोषधिमनस्पतिगन्धर्वापत्रसस्यैव समन्ताम्बरहरहविजाकृतेन समादित्येन वसभिः सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरुक्तां दिव्यं नभो गच्छतु यत्स्माहा आद्यशेषम् इन्द्राय जुहोमि स्वाहा आद्यशेषम् इन्द्राय जुहोमि स्वाहा अग्निस्तृत्यदो वेदस्तृत्यदो द्योस्तृत्यदो पृथिवीस्तृत्यदो ब्रह्माद्यास्तृत्यन्तां वोषधिमनस्पतिगन्धर्वापत्रसस्यैव मे दक्षिणपितृपितामहा प्रपितामहाश्चाक्षय्य मस्तु दृप्यन्तां मदितेन्वमुक्स्ताः नमदेन्वमुक्स्ताः दवस्तनेन्वमुक्स्ताः देवसमितः प्रासामीः आवाहन देवताभ्यो नमः यदा स्थानं प्रवेशयामि पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा सदसि सर्वमसि सर्वं मे भूयात् स्वाहा परेष्टो क्रमवजो अपावधीन् त्वेषं वजो अपावधीन् स्वाहा ऊर्ध्वं यज्ञं नगिरम्माजी वर्धमत्र मेधामश्मन् पृथिव्या दिवो वा विष्णुपदमा पृथिव्या स्वाहा पश्चिमतः परिधिमपनया दक्षिणतः परिधिमपनया उत्तरतः परिधिमपनया पश्चिमतो विष्णोः सुद्रमसि दक्षिणतो विष्णोः सुद्रमसि उत्तरतो विष्णोः सुद्रमसि प्राच्यां विष्णोः सुद्रमसि सर्वान्यान् परसमुख्या ग्रन्थीन् विश्रुत्यार्भिप्रोक्ष्य आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधयो मरुतां पृषदयस्तदिमं गच्छतो नो वृष्टिमेरयस्माहा शुद्ध्यन्तां देवसदनं शुद्ध्यन्तां देवसदनं भूतिस्मातेर्लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निवार्दयो भूतिः आदित्यः सोमो नमः प्रजायुषं जमदग्नेः कस्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषम् त्रयायुषं जमदग्ने कस्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषम् दीर्घायुत्वाय बलाय शताय शतं च वर्चसे त्रयायुषम् आपोहिष्टामयो भवस्तानमूर्जे दधातनामहेरणाय चक्षुषे यो पश्यवतमोरसस्तस्य भाजयते हरः मुषतीरिम मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा जनः यत्ते अग्ने तेजस्ते नाहं तेजस्मै भूयासं यत्ते अग्ने वर्चस्ते नाहं वर्चस्मै भूयासं यत्ते अग्ने हरस्ते नाहं हरस्मै भूयासं मय मेधामय प्रजामय यज्ञस्तेजो दधातमय मेधामय प्रजामयेन्द्रियन्द्रियं दधातमय मेधामय प्रजामय सूर्यो भ्राजो दधातु मन्त्रहीनं क्रियाहीनं भक्तिहीनं वदासनाय कृतमकारेण प्रायश्चित्तानि शेषानि होमकर्मात्मकानि मयि तानि शेषावशेषाणां कृष्णानुस्मरणं परमकायेन वाचा मनसेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेन्द्र समर्पयामि ब्रह्मणे नमः सोमाय नमः पुनः पादध्यानमेन समर्पयामि ब्रह्मणे नमः सोमाय नमः यदास्कं यदास्थानं प्रवेशयामि अग्निपुरुषाय नमः आच्योपहारन्निवेदयामि गुडोपहारन्निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि भगवत्समारोपणं सर्वं श्री श्रीनिवासार्पणम् अस्तु
పెడమరలి నవ్వినే పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు సిగ్గుబడి పెండ్లి కూతురు పేరంటాండ్ల నడిమి పెండ్లి కూతురు విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి